काल भैरव अष्टकम। संपूर्ण काल भैरव अष्टक, जिससे बाबा काल भैरव समस्त समस्याओं, दुख, रोग का निवारण करने हेतु सुनने के लिए विचारधारा चैनल को सब्सक्राइब, लाइक और शेयर जरूर करें। देवराज सेव्यमान पावनाम घृपंकजम व्याल यज्ञ सूत्र मिंदुशेखरम कृपाकर्म नारदादि योगिवृंद वंदितम दिगंबरम काशिका पुराधिनाथ कालभैरवम भजे। भानुकोटि भास्वरम भवाब्धितारकम परम नीलकंठ मीप्सितार्थ दायकम त्रिलोचन काल काल मंबुजाक्षमक्षशूलमक्षरम काशिका पुराधिनाथ कालभैरवम भजे। शूलटंक पाशदंड पाणी मादिकारणम श्याम कायमादिदेव मक्षरम निराम्यम भीम विक्रमं प्रभुं विचित्रतांडव प्रियं काशिका पुराधिनाथ कालभैरवम भजे। भुक्ति मुक्ति दायकं प्रशस्त चारु विग्रहें भक्तवत्सलम स्थितं समस्त लोक विग्रहें विनिक्व नन्मनोज्ञ हेम किंकिणील सत्कटिन काशिका पुराधिनाथ कालभैरवम भजे। धर्म सेतुपालकं त्वधर्म मार्ग नाशन कर्मपाश मोचकं सुशर्मधायकं विभुं स्वर्ण वर्ण शेषपाश शोभितांगमंडलम काशिका पुराधिनाथ कालभैरवम भजे। रत्न पादुका प्रभाभिराम पाद्युग्मकम नित्यम द्वितीय मिष्टदैवतम निरंजनम मृत्यु दर्प नाशन कराल दंष्ट्र मोक्षणम काशिका पुराधिनाथ कालभैरवम भजे। अट्टहास भिन्न पद्म जांडकोश संततिन दृष्टि पात नष्ट पाप जाल मुग्र शासन अष्ट सिद्धि दायकम कपाल मालिकाधरम काशिका पुराधिनाथ कालभैरवम भजे। भूत संघ नायकम विशाल कीर्ति दायकम काशी वास लोक पुण्य पापशोधकम विभुम नीति मार्ग कोविदम पुरातन जगतपतिन काशिका पुराधिनाथ कालभैरवम भजे। फल श्रुति कालभैरवाष्टकम पठंती ये मनोहरम ज्ञान मुक्ति साधन विचित्र पुण्यवर्धनम शोक मोह दैन्यलोभ कोपताप नाशन प्रयांति कालभैरवाम घृसन्निधिं नराध्रुवम इति कालभैरवाष्टकम संपूर्णम।